नमो नमः सुहृदः। विगते पाठे आशीर्लिङ्लकार प्रक्रियायां किङिति च इति सूत्रं व्याख्यायमानम् आसीत्। तत्र ङिद् ग्रहण प्रयोजनं संक्षेपतः व्याख्यातम्। यद्यपि तद्विषये व्याख्यातृभिः आचार्यैः विस्तरशः विचारः कृतः वर्तते, परन्तु अत्र पाठे विस्तरभिया स विचारः न प्रतन्यते। यदि भवतां कस्यचित् कोऽपि प्रश्नः स्यात् तर्हि उत्थापयितुं शक्यते। अग्रिमे पाठे तस्य समाधानं विधातुम् अस्माभिः प्रयतिष्यते। वयं ङिद् ग्रहण प्रयोजनं तावदेव व्याख्याय अग्रे सरामः। सूत्रेऽस्मिन् वृत्तौ उक्तं गित् कित् ङिन् निमित्ते। अस्य तात्पर्यम् इदं यत् किङिति च इत्यत्र या सप्तमी सा अत्र आचार्यैः व्याख्यातृभिः निमित्तार्थिका स्वीकृता। अतः किङिति इत्यस्य अर्थः कृतः गित् कित् ङिन् निमित्ते। गुणवृद्धि इत्यस्य विशेषणम् इदं पदम्। अत्र प्रश्नः उपस्थापयितुं शक्यते यत् किङिति इति सप्तमी परसप्तमी एव कुतो न स्वीकृता। गिति किति ङिति च परे इग्लक्षणे गुणवृद्धि न स्तः इत्येव अर्थः स्वीक्रियताम्। कस्मात् हेतोः अत्र सप्तम्याः निमित्तकार्थकत्वं स्वीकृतं ग्रन्थकृता। अयं प्रश्नः सम्भवितुम् अर्हति। अतः प्रश्नोऽयं समाधातव्यः। अत्र इदं समाधानं वक्तुं शक्यते यत् गिति किति ङिति च परे गुणवृद्धि न स्तः इत्यर्थे स्वीकृते छिन्नं भिन्नम् इत्यादौ कित् प्रत्ययः वर्तते, अक्तौ प्रत्ययः। तस्मिन् प्रत्यये परे तदव्यवहित पूर्वः स्थानी इक् न वर्तते, किन्तु मध्ये अन्त्यवर्णस्य धातोः दकारस्य व्यवधानं वर्तते। छिद् त भिद् त इत्यत्र यः कित् प्रत्ययः त इति प्रत्ययः तस्य अयश्च गुणस्य स्थानी उपधाभूतः इकारः तयोर्मध्ये दकारस्य व्यवधानं वर्तते। परे गिति किति ङिति परे गुणवृद्धि नास्तः इकः स्थाने इत्यर्थे स्वीकृते तु गित् कित् ङिदव्यवहित पूर्वस्य इकः स्थाने गुणवृद्धि नास्तः इत्येव अर्थः स्यात्। यत्र गित् कित् ङित् प्रत्ययापेक्षया स्थानिनः इकः अव्यवहित पूर्वत्वं वर्तते तत्रैव इदं सूत्रं
निषेधाय प्रवर्तेत यथा चितं स्तुतम् इत्यादौ। तत्र तु स्थानी इकारः उकारः क्तो प्रत्यया व्यवहित पूर्वो वर्तते, अतः तत्र निषेधः स्यात्। तत्र च निषेधं कृत्वा इदं सूत्रं चरितार्थं भवेत्। अतः एतदपि वक्तुं न शक्यते यद् येन नाव्यवधानं तेन व्यवहितेपि इति वचनेन दकार व्यवधानेपि छिन्नं भिन्नम् इत्यत्र गुणनिषेधो भवितुम् अर्हति इति वक्तुं न शक्यते। कुतः? यतो हि सूत्रं तु चितं स्तुतम् इत्यादौ गुणनिषेधं विधाय चरितार्थम्। यदि वचनम् अचरितार्थं स्यात् तदा येन नाव्यवधानं तेन व्यवहितेपि इति वचनेन एकवर्ण व्यवधानेपि गुणः वा गुणनिषेधो वा साधयितुं शक्येत, यथा पुगन्त लघुपदस्य च इत्यत्र उक्तम्। ज्ञातम्? अवगतः अर्थः? तन्माभूत् छिन्नं भिन्नम् इत्यादौ गुणनिषेधापत्तिर् मा भूत् अपितु गुणनिषेधः यथा संपद्येत तदर्थं सप्तम्याः निमित्तकार्थकत्वम् अंगीकर्तव्यम्। तथा स्वीकृते तु नास्ति कोऽपि दोषः। यदा उच्यते गित् कित् ङिन् निमित्ते ये गुणवृद्धि ते न भवतः, अत्र छिन्नं भिन्नम् इत्यत्र कित् प्रत्ययः वर्तते, क्त प्रत्ययः तन्निमित्तकः गुणः प्राप्तः। छिद् भिद् धातुओः उपधाभूतस्य इकः इकारस्य पुगन्त लघुपदस्य च इत्यनेन गुणः प्राप्तः। स्वगुणः कित् प्रत्यय निमित्तकः, अतादृशस्य गुणस्य तादृश्याः वृद्धिर्वा निषेधः अनेन क्रियते। यथा चितं स्तुतम् इत्यत्र क्त प्रत्यय निमित्तकः गुणः प्राप्तः अस्ति, तथैव छिन्नं भिन्नम् इत्यत्रापि क्त प्रत्यय निमित्तकः गुणः प्राप्तः अस्ति उपधायाः इकारस्य, तस्य निषेधः अनेन सूत्रेण भवितुम् अर्हति, नास्ति कोऽपि दोषः। अतः सप्तम्याः निमित्तकार्थकत्वम् आचार्यैः व्याख्याकृद्भिः स्वीकृतं वर्तते। अतएव अर्थः कृतः गित् कित् ङिन् निमित्ते के गुणवृद्धि ते न भवतः। पुनः कीदृशे गुणवृद्धि न भवतः? इग्लक्षणे गुणवृद्धि न भवतः इत्युक्तम्। कथम् अयम् अर्थः जायते? इको गुणवृद्धि इति सूत्रात् इकः इति पदम् अनुवर्त्यते। किङिति च इति सूत्रे च शब्दः इत्यर्थको वर्तते इति पूर्वस्मिन् पाठे व्याख्यातम्। इकः च अर्थात् इति उच्चार्य विहिते ये गुणवृद्धि ते न भवतः। कयोः गुणवृद्ध्योः निषेधः अनेन क्रियते? ये गुणवृद्धि इकः इति षष्ठ्यन्तं पदम् उच्चार्य विहिते वर्तेते, तयोः एव निषेधः क्रियते। यत्र इकः इत्यस्य पदस्य उच्चारणं नास्ति तत्र भवतु नाम गुणस्य वृद्धेः वा इकः स्थाने प्राप्तिः, तयोः गुणवृद्ध्योः निषेधः अनेन न क्रियते। अपितु यत्र इकः इति षष्ठ्यन्तं पदम् उच्चार्य गुणवृद्ध्योः विधानं वर्तते, तयोः एव गुणवृद्ध्योः किङिति च इति सूत्रेण निषेधः क्रियते। अत एव उक्तम् इगलक्षणे ये गुणवृद्धि ते न भवतः।
अस्य व्याख्यानस्य फलं किं जातम्? कुत्र अनेन गुणनिषेधः यः अनिष्टः स न भवति, तदर्थं वक्तव्यम् लिगोः अपत्यं पुमान् लैगवायन। अत्र लिगु शब्दात् अपत्ये अर्थे नडादिभ्यः फक् इति सूत्रेण तद्धितः फक् प्रत्ययो विहितः। सः फक् प्रत्ययः कित् वर्तते? तस्मिन् फकि परे लिगु शब्दस्य आदेः अचः इकारस्य वृद्धिर्भवति किति च इति सूत्रेण। किति च इति सूत्रेण किति प्रत्यये परे किं भवति? प्रकृतेः आदेः अचो वृद्धिर्भवति। लिगु शब्दस्य आदिः अच् इकारः, तस्य इकारस्य स्थाने वृद्धिर्भवति ऐकारः, लैगु इति रूपं जायते। एवं अन्त्यस्य उकारस्य स्थाने गुणः भवति, और गुणः इति सूत्रेण। एते गुणवृद्धि एक स्थानिके एव स्तः। प्रकृतेः आदिः इकारः इक् वर्तते, अन्त्यः उकारः अपि इक् वर्तते। त इकः एव स्थाने गुणः भवति, इकः एव स्थाने वृद्धिर्भवति लैगवायनः इति प्रयोगे। यदि किङिति च इति सूत्रे इग लक्षणे इति अनुक्त्वा इक स्थानिके इति उच्येत। इकः स्थाने ये गुणवृद्धि ते न भवतः यदि एतादृशः अर्थः क्रियेत तर्हि लैगवायनः इत्यत्रापि किङिति च इति सूत्रेण इकः आदेः इकारस्य वृद्धिर्निषिध्येत, तथा इकः अन्त्यस्य उकारस्य और गुणः इति गुणोऽपि निषिध्येत। तयोः निषेधो मा भूत् इत्यर्थं वक्तव्यम् इग लक्षणे। स अर्थः कथं संपद्यते इति उक्तमेव। इग लक्षणे इत्युक्ते किति च इति वृद्धिः इग लक्षणा नास्ति। तत्र तु आदेः अचः अनुवृत्तिरस्ति, तद्धिते श्वचाम् आदेः अचाम् आदेः अचो वृद्धिर्भवति। अचः इति पदम् उच्चार्य वृद्धिर्विहिता अस्ति। और गुणः इत्यत्र तु उ शब्दस्य षष्ठ्याम् ओः इति रूपं वर्तते। उकारम् उच्चार्य वृद्धि गुणः विहितो वर्तते। अतः और गुणः इति गुणोऽपि इग लक्षणो नास्ति। किति च इति वृद्धिरपि इग लक्षणा नास्ति। यतो हि तयोः सूत्रयोः इकः इति पदस्य उच्चारणं स्थानितया नास्ति। अतः तयोर् गुणवृद्ध्योर् निषेधो न भवति किङिति च इति सूत्रेण। आदेः इकारस्य वृद्धिरपि भवति, अन्त्यस्य उकारस्य गुणोऽपि भवति। उकारस्य गुणे उकारे कृते लैगो फकारस्य आयनादेशे ओकारस्य अवादेशे लैगवायन इति रूपं सिद्ध्यति। अतः गीतकरण प्रयोजनम् अपि उक्तम्। सप्तम्याः निमित्तकार्थकत्व प्रयोजनम् अपि उक्तम्। इग लक्षणे एतादृशार्थकरणस्यापि प्रयोजनम् उक्तम्। मन्ये संक्षिप्ततया किङिति च इति सूत्रस्य व्याख्यानं संजातं। यावत् भवतां कृते उपयुज्यते तावत् उक्तं। व्याख्यानं तु अत्र बहु विस्तृतं वर्तते। तत् अस्माकं इदानीं लक्ष्यं नास्ति, लक्ष्यमस्ति रूप साधनं। तदर्थं सूत्रार्थ करण प्रसंगे एतावान् एव अर्थः
यह उक्तः तावान् एव उपयुज्यते। अतः वयम् अग्रे सरामः। भूधातोः आशीर्लिङ्गि रूपाणि तु सर्वाणि साधितानि एव। विगते पाठे पुनः एक बारं तानि रूपाणि उच्यन्ते। भूधातोः आशीर्लिङ्गि प्रथम पुरुषे भूयात् भूयास्तां भूयासुः, मध्यम पुरुषे भूयाः भूयास्तं भूयास्ता, उत्तम पुरुषे च भूयासं भूयास्व भूयास्मा। एतानि रूपाणि साधितानि। यासुतः कित्वात् धातोः उकारस्य स्थाने प्राप्तस्य गुणस्य निषेधो भवति किंति च इति सूत्रेण। अग्रे भूधातोः लुङ् लकारस्य प्रक्रिया वक्तव्या। लुङ् लुकारो भवति लुङ् अनेन सूत्रेण। एतावदेव सूत्रं वर्तते लुङ्। अस्मिन् सूत्रे धातोः इत्यस्य अधिकारः वर्तते, अतः तस्य पदस्य अनुवृत्तिरस्ति। किंच भूते इत्यस्य अधिकारो वर्तते, तस्यापि अनुवृत्तिर्भवति। अतः लुङ् इति सूत्रस्य अर्थो भवति भूते अर्थे, अर्थात भूतकालिक क्रियायां विद्यमानो यो धातुः, तस्मात् धातोः किं भवति लुङ् लकारः भवति। कस्मात् धातुः भवति लुङ्, यह धातुः भूतकालिक क्रियावाचकः। कालस्य क्रियायाम् अन्वयो भवति, अतः भूते अर्थात भूतकालिकी या क्रिया, तस्याः क्रियायाः वाचकः कः धातुः, तस्मात् धातोः भवति लुङ् लकारः। सत्तार्थकात् भूधातोः भूतकाले कर्तरि अर्थे लुङ् इति सूत्रेण लुङ् लकारो भवति। सर्वत्र लकारः अवशिष्यते, अन्ययोः वर्णयोः इति संज्ञायां लोपो भवति। भू ल इति स्थिते लकारस्य स्थाने तिवादयः आदेशाः भवन्ति। प्रथम पुरुष एकवचने तिब् भवति, भू ति इति रूपं जातं। यथा लङि तथैव लुङि लृङि च अडागमो भवति। लुङ् लङ् लृङ् छडुदात्तः इति सूत्रेण लुङि परे धातोः अडागमः टित्वात् आदिः भवति। अ भू ति लकारस्य स्थाने तिवादेशः अभूति इति रूपं जातम्। ते इकारस्य लोपो भवति इतश्च इति सूत्रेण अभूत इति रूपम्। तिपः सार्वधातुक संज्ञा अस्ति, तिंशित् सार्वधातुकम्। सार्वधातुकत्वात् कर्तरि अर्थे विहितत्वाच्च शप विकरणः प्राप्नोति। कर्तरि शप अनेन सूत्रेण शप प्राप्तः अस्ति। तं शपं बाधित्वा लुङि लकारे च्लिः प्रत्ययो भवति। तदर्थं सूत्रं वर्तते च्लि लुङि। लुङि लकारे सर्वत्र सर्वेभ्यः धातुभ्यः तत्तत् शबादीन् विकरणान् तांस्तान् विकरणान् भ्वादौ शब् विकरणः अदादौ अपि शपि लुक् भवति। जुहोत्यादौ शपः श्लुः भवति। दिवादौ शन भवति। एवमेव तेषु तेषु गणेषु ते ते विकरणाः भवन्ति। तान् सर्वान् प्राप्तान् विकरणान् बाधित्वा लुङि लकारे
किं भवति च्ली लुङि इति सूत्रेण च्लिः प्रत्ययो भवति। तस्य च्लेः स्थाने सिच् आदेशो भवति। च्लेः सिच् इति सूत्रेण अर्थः स्पष्टः। धातुर्विहितस्य च्लेः स्थाने सिच् आदेशः स्यात्। अतः अत्यन्तं स्पष्टतया अस्य वृत्तिः न विहिता। च्ली लुङि इति सूत्रे च्ली इति लुप्त प्रथमैकवचनान्तं पदं वर्तते इत्यपि ज्ञातव्यं। तत्र विभक्तिः न श्रूयते। च्ली अत्र प्रथमा लुप्ता वर्तते। च्ली लुङि लुङि लकारे च्लिः प्रत्ययो भवति इति सूत्रस्य अर्थः। च्लेः सिच् इत्यत्र च्लेः इति षष्ठ्यन्तं सिच् इति प्रथमैकवचनान्तम्। अतः अर्थो जायते च्लेः स्थाने सिच् आदेशो भवति। इचौ इतौ सिच् आदेशे सिच् प्रत्यये इकारस्य इत्संज्ञा भवति। उपदेशे अनुनासिकत्वात् चकारस्यापि इत्संज्ञा भवति। अन्त्ये हल्त्वात् तयोः लोपो भवति। तयोर्लोपो भवति। लोपे कृते सकारः अवशिष्यते। अ भू स त इति रूपं जातम्। अत्र यथा लुङ् सूत्रेण भूतकालिक क्रियावाचकात् धातोः लुङ् लकारो विहितः, तथैव लुङ् लकार विधायकं सूत्रद्वयम् अपि प्रसंगात् अत्र उक्तमस्ति। तदपि अत्रैव ज्ञातव्यम्। माङि लुङ् अनेनापि सूत्रेण धातोः लुङ् लकारो भवति। यदा लुङ् इति सूत्रेणैव लुङ् लकारो विहितः सर्वेभ्यः धातुभ्यः भूते काले, तदा माङि लुङ् इति सूत्रं किमर्थम् इति प्रश्नः जायेत। अतः समाधानं कृतं सर्वलकारापवादः। लुङ् इति सूत्रेण तु केवलं भूते अर्थे लुङ् भवति। अनेन तु माङि माङ् इति शब्दस्य प्रयोगे वाक्ये माङ् इति अव्ययस्य प्रयोगे कृते सति सर्वान् लकारान् बाधित्वा, वर्तमाने लटम् अपि बाधित्वा, भविष्यति ऋटं लृङं च बाधित्वा, भूतेपि अन्यान् लकारान् लिटं लङं बाधित्वा केवलं लुङ् एव लकारो भवति, नान्यो लकारो भवति इत्याशयेन इदं सूत्रं विहितं। माङि लुङ् माङि लुङ् अर्थात वाक्ये माङि शब्दे प्रयुज्यमाने सति धातोः सर्वेषां लकाराणां स्थाने सर्वेषु लकारेषु प्रयोक्तव्येषु केवलं लुङ् लकारः एव प्रयोक्तव्यः इति ज्ञेयम्। अतएव उक्तं सर्वलकारापवादः। स्मोत्तरे लङ्च स्मोत्तरे लङ्च इति सूत्रे माङि लुङ् इति सूत्रम् अनुवर्तनीयम्। स्मोत्तरे इति माङि इत्यस्य विशेषणं स्मः उत्तरं यस्य यस्मात् वा तत् स्मोत्तरं तस्मिन् स्मोत्तरे माङि सति। स्म शब्दः उत्तरः परः यस्मात् तादृशः यः माङ् शब्दः अर्थात् मा स्म। मा स्म इति शब्दे वाक्ये प्रयुज्यमाने सति लङ् लकारोऽपि भवति। लङ् च चात् लुङ् अपि गृह्यते अर्थात् लकारद्वयं भवति। सर्वलकारापवादः। सर्वान् लकारान् बाधित्वा मा स्म इति शब्दे वाक्ये प्रयुज्यमाने सति लङ् लकारोऽपि भवति, पक्षे लुङ् लकारोऽपि भवति। पर्यायेण एतौ द्वौ अपि लकारौ भवतः। एवं च लुङ् लकार विधायकं सूत्रत्रयम् अत्र उपदिष्टम्।
इदानीं प्रक्रियायाम् अ भू स त इति रूपं जातम् अस्ति। अग्रे सिचो लोपार्थं सूत्रं वर्तते। गातिस्था घू पा भूभ्यः सिचः परस्मैपदेषु। त्रीणि पदानि वर्तन्ते। तत्र गातिस्था घुपा भूभ्यः इति पंचमी बहुवचनान्तं, सिचः इति षष्ठे एकवचनान्तं, परस्मैपदेषु इति सप्तमी बहुवचनान्तं। अतः सूत्रस्य अर्थो जायते एभ्यः सिचो लुक् स्यात्। एभ्यः उपदिष्टेभ्यः धातुभ्यः गाति स्था घू पा भू एतेभ्यः धातुभ्यः। गाति इत्यत्र स्थिपा निर्देशो वर्तते। गाति ही अर्थात गा धातुः, स्था धातुः, घू घू संज्ञको धातुः, धा धा घदाप इत्यनेन दारूपस्य धारूपस्य च धातुः घू संज्ञा भवति। अदाप अर्थात दाप दैपौ विना। धाप धातुं परित्यज्य दैप धातुं च परित्यज्य अन्ये ये दारूपाः धारूपाश्च धातवः सन्ति तेषां घू इति संज्ञा भवति। घू शब्देन ते धातवः ग्राह्याः। एवं पा धातुः भू धातुः एभ्यः धातुभ्यः किं भवति? परस्य सिचो लोपो भवति। गा धातवः अनेके सन्ति। पा धातु अपि द्वौ स्तः। तत्र कस्य गा धातोः अत्र ग्रहणम् अस्ति, कस्य वा नास्ति। एवं पा धातोः कस्य ग्रहणम् अस्ति, कस्य वा नास्ति इति शंका स्वाभाविक रूपेण भवितुम् अर्हति। अतः तस्य प्रश्नस्य समाधानम् अत्र ग्रंथकृता कृतं। गापौ इह इणादेश पिबति गृह्येते। गा शब्देन इणादेशः गा धातुः ग्राह्यः। इण धातुः वर्तते अदादौ इणगतौ इति धातुः वर्तते। एति इतः यन्ति। तस्य इणः स्थाने गा आदेशो भवति लुङि लकारे। इणो गा लुङि इति सूत्रेण इण धातोः स्थाने गा आदेशो भवति। तस्य गा धातोः अत्र ग्रहणं वर्तते। नान्यस्य अन्यः गा धातुः वर्तते। गांग गतौ भ्वादौ भ्वादौ गांग इति ङित् धातुः वर्तते। आत्मनेपदी अस्ति। गाते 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 वचनत्रये रूपं भवति। तस्य ललिलकारे प्रथम पुरुषे त्रिषु वचनेषु गाते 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 इति रूपं भवति। तस्य तु अत्र ग्रहणं नास्ति। कुतो नास्ति? यतो हि सः धातुः तु आत्मनेपदी वर्तते। अयं लुक् भवति परस्मैपदे। परस्मैपदेषु इत्युक्तं सूत्रे। अतः तस्य ग्रहणम् अत्र नास्ति। अन्यः गा धातुः अस्ति जुहोत्यादौ, परन्तु सः छान्दसः वर्तते। छन्दसि एव स धातुः प्रयुज्यते। जिगाति देवान् जिगाति सुम्नयुः इति तत्र उदाहरणं प्रदत्तम् अस्ति। जिगाति इति रूपं भवति। तस्यापि ग्रहणम् अत्र नास्ति। यतो हि सः छान्दसः अस्ति। छन्दसि तु दृष्टानुविधिर्भवति। यानि रूपाणि दृष्टानि तेषां साधनं यथा स्यात्
स्वविधि प्रयोक्तव्यो भवति नान्यः। छन्दसि सर्वे विधयः वैकल्पिकाः सन्ति। सर्वे विधयश्छन्दसि विकल्प्यन्ते। अतः यदि तस्य धातोः क्वचित् तादृशं रूपं दृष्टं भवेत् वेद प्रयोगेषु तदा तत्र सिचो लोपो भविष्यति, नो चेत् तत्र अस्य सूत्रस्य प्रवृत्तिर् नास्ति। छान्दसत्वात् तस्यापि ग्रहणम् अत्र नास्ति। अन्यः अदादौ इण् धातुः वर्तते तस्य गा आदेशो भवति लुङि, तस्य ग्रहणम् अस्ति। इङ् धातुः वर्तते इङ् अध्ययने अदादौ एव, सोपि ङित् वर्तते तस्य गाङ् आदेशो भवति विभाषा लुङ् लिङ्गोः इति सूत्रेण, किन्तु तस्यापि ग्रहणं भवितुं नार्हति यतो हि सः आत्मनेपदी वर्तते। अस्य प्रवृत्तिः परस्मैपदे भवति। एवमेव इक् धातुः वर्तते अदादौ एव इक् स्मरणे, तस्यापि गा आदेशो भवति। इणवदिक इति वक्तव्यम् इति वार्तिकेन इणवद् भावेन। इक् धातोः इणवद् भावं कृत्वा यथा इणः स्थाने गा आदेशो भवति तथैव इकः स्थानेपि गा आदेशो भवति। तस्य ग्रहणम् इणः स्थाने आदिष्टस्य अथवा इकः स्थाने आदिष्टस्य तस्यापि इणवद् भावेनैव भवति। सोऽपि आदेशः इणः एव मन्तव्यः। तस्य इणादेशस्य गा धातोः अत्र ग्रहणम् अस्ति। येषां येषां ग्रहणं नास्ति तेषां उच्चारणम् अत्र अस्माभिः विहितम् एव। ये आत्मनेपदिनः सन्ति तेषां ग्रहणं नास्ति। एवं पा धातुः एकः भ्वादौ वर्तते। पानार्थकः पापाने यस्य पिबादेशेन पिबति इत्यादि रूपाणि भवन्ति लडादिषु। एकश्च अदादौ वर्तते पा रक्षणे रक्षार्थकः लुग् विकरणः। तत्र लुग् विकरणा लुग् विकरणयोरलुग् विकरणस्यैव ग्रहणम् इति परिभाषया यः अलुग् विकरणः पानार्थकः बहुवादिकः पा धातुः तस्य ग्रहणम् अत्र ज्ञातव्यम्, न तु लुग् विकरणस्य आदादिकस्य रक्षणार्थकस्य पा धातुः। भ्वादौ यः पानार्थकः धातुः तस्य ग्रहणम् अत्र अस्ति। तस्मात् परस्य सिचो लोपो भवति लुङि, अतः अपात् इति रूपं जायते। यः अदादौ पारक्षणे इति धातुः वर्तते तस्मात् परस्य सिचो लोपो अनेन सूत्रेण न भवति, अतः तस्य अपासीत् इति रूपं भवति। एवं च भेदः वर्तते। अतएव उक्तं गापा विहेणादेश पिबति गृह्यति। गापौ इह अस्मिन् सूत्रे गा धातुः पा धातुश्च क्रमशः इणादेश रूपः और पिबति ही अर्थात यस्य पा धातुः स्थाने पिबादेशो भवति। पा ग्राद मा स्थाम ना दान दृश्यर्ति सर्ति शद शदाम पीब जिघ्र धाम तिष्ठ मन यच्छ पश्यर्च्छ धौ श्रीय सीधाः। अनेन सूत्रेण पा धातुः स्थाने पिबादेशो भवति। शिति प्रत्यये परतः संज्ञक शकारादौ प्रत्यये परतः शपीष्यानि इत्यादिषु तयोः ग्रहणम् अस्ति। अनेन सूत्रेण
भू धातोः परस्य सिचो लोपो भवति। परिगणितेषु धातुषु भू धातुरपि वर्तते। भू धातोः परः यः सिच् तस्य लोपः संजातः। सिचः लोपे कृते किं रूपं स्थितम् अभूत इति। इदानीं तिपि प्रत्यये परे भू धातोः उकारस्य स्थाने सार्वधातुकार्धधातुकयोः इति सूत्रेण गुणः प्राप्तो भवति। तम गुणं निषेधितुं सूत्रमुच्यते भूसुवोस्तिङि। पदद्वयं वर्तते सूत्रे। भूसुवोः इति एकं पदं, तिङि इति द्वितीयं पदं। भूसुवोः इत्यत्र षष्ठी द्विवचनं, तिङि इत्यत्र सप्तमी एकवचनम्। अत्र अनुवर्तनीयानि पदानि सन्ति। सार्वधातुके इति पदम् अनुवर्त्यते। नाभ्यस्तस्याचि इति सार्वधातुके इति सूत्रात्। तस्मादेव सूत्रात् ण इत्यपि पदम् अनुवर्तनीयं भवति। न तिङि इति तु सूत्रे वर्तते एव। गुणः इत्यपि अनुवर्त्यते। मिदेर् गुणः इति सूत्रात्। त्रीणि पदानि अनुवर्तनीयानि। तेषु अनुवृत्तेषु सूत्रस्य अर्थो भवति भू सु एतयोः सार्वधातुके तिपि परे गुणो न स्यात्। सार्वधातुके तिपि सार्वधातुक संज्ञकः यः तिङ्, तिप् नहीं तिङ्, सार्वधातुक संज्ञकः यः तिङ्, तस्मिन् तिङि परे अनयोः धातुओः इकः यः गुणः प्राप्तः सार्वधातुकार्धधातुकयोः इत्यनेन स गुणः अनेन सूत्रेण निषिध्यते। गुणो न भवति। कुत्र न भवति? सार्वधातुके तिङि परे। कयोः न भवति? भूसु एतयोर्न भवति। अत्र सार्वधातुकः तिङ् तिप् प्रत्ययः वर्तते। तस्मिन् परे अव्यवहित पूर्वः भू धातुः वर्तते। तस्य उकारस्य गुणः प्राप्तः अस्ति सार्वधातुकार्धधातुकयोः इत्यनेन। तस्य अनेन निषेधः क्रियते भूसुवोस्तिङि इत्यनेन। गुणो न भवति। अतः अभू स त अभूत सिचस्तु लोपो जातः। अभूत इति रूपं स्थितम्। रूप सिद्धिस्तु एतावदेव भवति। अभूत अभूत इति, किन्तु अत्र प्रक्रिया अवशिष्यते। तिपः तकारस्य अप्रिक्तस्य ईडागमः प्राप्तो भवति। तां प्रक्रियां अग्रिमे पाठे वर्णयिष्यामः। समयाभावात् अत्रैव पाठविरामो भवतु। ओम शांति शांति शांति।